ज्वर व्याधि शांति हेतु ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च उषा स्मरण मात्रेण ज्वर व्याधि विमुच्यते। ओम श्री कृष्ण बलभद्रं च प्रद्युम्नः अनिरुद्ध च
उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च
उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च
उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च
उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते। ॐ श्रीकृष्णबलभद्रं च प्रद्युम्नः अनिरुद्धः च उषास्मरणमात्रेण ज्वरव्याधिविमुच्यते।